ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ पञ्चषष्टितमोऽध्यायः। श्रीशुक उवाच बलभद्र कुरुश्रेष्ठ भगवान् रथमास्थितः सुहृद्दिदृक्षुरुत्कण्ठः प्रययौ नन्दगोकुलं परिष्वक्तश्चिरोत्कण्ठैः गोपैर्गोपीभिरेव च रामोऽभिवाद्य पितरौ आशीर्भिरभिनन्दितः चिरं नः पाहि दाशार्ग सानुजो जगदीश्वरः इत्यारोप्याङ्कमालिङ्ग्य नेत्रैर्शिशिचतुर्जलैः गोपवृद्धांश्च विधिवद् यविष्टैरभिवन्दितः यथा वयो यथा सख्यं यथा सम्बन्धमात्मनः समुपेत्यात गोपालान् हास्यहस्तग्रहादिभिः विश्रान्तं सुखमासीनं पप्रच्छुः पर्युपागताः पृष्ठाश्चानामयं स्वेषु प्रेमगद्गदया गिरा कृष्णे कमलपत्राक्षे सन्न्यस्ता किल राधसः कच्चिन्नो बान्धवा राम सर्वे कुशलमासते कच्चित् स्मरतनो राम यूयं धारसुतान्विताः दिष्ट्या कंसो हतः पापो दिष्ट्या मुक्ता सुहृज्जनाः निहत्य निर्जित्य रिपुन् दिष्ट्या दुर्गं समाश्रिताः गोप्यो हसन्त्यः पप्रच्छु रामसन्दर्शनाधृताः कच्चिदास्ते सुखं कृष्णः पुरस्त्रीजनवल्लभः कच्चिस्मरति वा बन्धून् पितरं मातरं च सः अप्यसौ मातरं द्रष्टुं सकृदव्यागमिष्यति अपि वा स्मरते स्माकम् अनुसेवां महाभुजः मातरं पितरं भ्रातॄन् पतीन् पुत्रान् स्वश्रूरपि यदर्थे जयिमदाशार्ह दुस्त्यजान् स्वजनान् प्रभो तानः सद्यः परित्यज्य गतसञ्चिन्न सौहृदः कथं नु तादृशं स्त्रीभिः न श्रद्धीयेत भाषितं कथं नु गृह्णत्यनवस्थितात्मनो वचः कृतघ्नस्य बुधाः पुरस्त्रियः गृह्णन्ति वैचित्रकतस्य सुन्दरः स्मितावलोकोच्छ्वसितस्मरातुरागां किं नस्तत्कथया गोप्यः कथा कथयता पराः यात्यस्माभिर्विना कालो यदि तस्य तथैव नः इति प्रहसितं शौरेः जल्पितं चारुवीक्षितं गतिं प्रेम परिष्वङ्गं स्मरन्त्योरुरुदुस्त्रियः सङ्कर्षणस्ताः कृष्णस्य सन्देशैर्हृदयङ्गमैः सान्त्वयामास भगवान् नानानुनयकोविदः द्वौ मासौ तत्र चावात्सीत् मधुं माधवम् एव च रामः क्षपासु भगवान् गोपीनां रतिमावहन् पूर्णचन्द्रकलामृष्टे कौमुदी गन्धवायुना यमुनोपवने रेमि सेविते स्त्रीगणैर्वृतः वरुणप्रेषिता देवी वारुणी वृक्षकोटरात् पतन्ती तद्वनं सर्वं स्वगन्धेनाध्यवासयत् तं गन्धं मधुधाराया वायुनोपहृतं बलः आग्रायोपगतस्तत्र ललनाभिसमं पपौ उपगीयमानचरितो वनिताभिर्हलायुधः वनेषु व्यचरत् क्षीभो मदविह्वललोचनः स्रग्व्येककुण्डलो मत्तो वैजयन्त्या च मालया बिभ्रत्स्मितमुकाम्बोजं स्वेदप्रालेयभूषितं
स आजुहाव यमुनां जलक्रीडार्थम् ईश्वरः निजं वाक्यमनाधृत्य मत्त इत्यापगाम्बलः अनागतां हलाग्रेण कुपितो विचकर्षः पापे त्वं मामवज्ञाय यन्नायासि मया हुता नेष्ये त्वां लाङ्गलाग्रेण शतधा कामचारिणीम् एवं निर्भर्सिता भीता यमुना यदुनन्दनम् उवाच चकिता वाचं पतिता पादयोर्नृप राम राम महाबाहो न जाने तव विक्रमं यस्यैकांशेन विद्रुता जगति जगतः पते परं भावं भगवतो भगवन्मामजानतीं मोक्तुमर्हसि विश्वात्मन् प्रपन्नां भक्तवत्सल ततो व्यमुञ्चद्यमुनां याचितो भगवान् बलग विजगाग जलं स्त्रीभिः करेणुभिरिवे भराटे कामं विहृत्य सलिलाध उत्तीर्णायासिताम्भरे भूषणानि महार्हानि ददौ कान्तिशुभां सृजम् वसित्वा वाससि नीले माला मामुच्य काञ्चनीं रेजे स्वलङ्कृतो लिप्तो माहेन्द्र इव वारणः अद्यापि दृश्यते राजन् यमुना कृष्टवर्त्मना बलस्यानन्तवीर्यस्य वीर्यं सूचयतीव हि एवं सर्वानिशायाता एकेव रमतो व्रजे रामस्याक्षिप्तचित्तस्य माधुर्यैर्व्रजयोषिताम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवविजये यमुनाकर्षणं नाम पञ्चषष्टितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ षट्षष्टितमोऽध्यायः। श्रीशुक उवाच नन्दव्रजं गते रामे करुषाधिपतिर्नृप वासुदेवोऽहमित्यज्ञो दूतं कृष्णाय प्राहिणोत् त्वं वासुदेवो भगवान् अवतीर्णो जगत्पतिः इति प्रस्तोभितो बालैः मेन आत्मानमच्युतं दूतं च प्राहिणोन्मन्दः कृष्णायाव्यक्तवर्त्मनि द्वारकायां यथा बालो नृपो बालकृतो बुधः दूतस्तु द्वारकां येत्य सभायामास्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत् वासुदेवोऽवतीर्णोऽहम् एक एव न चापरः भूतानामनुकम्पार्थं त्वं तु मिथ्याभिधां त्यज यानि त्वम् अस्मच्चिह्नानि मौढ्याद् बिभर्षि सात्वत त्यक्त्वैहि मां त्वं शरणं नो चेद्देहि ममाहवम्। श्रीशुक उवाच कत्तनं तदुपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उग्रसेनादयः सभ्या उच्चकैर्जगसुस्तधा उवाच दूतं भगवान् परिहासकथामनो उत्स्रक्ष्ये मूढञ्चिह्नानि यैस्त्वं एवं विकर्तसे मुखं तदभिधायाज्ञ कङ्कगृद्रवटैर्वृतः शयिष्यसे हितस्तत्र भविता शरणं शूनाम् इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत् कृष्णोऽपि रथमास्ताय काशीम् उपजगामः
पौण्ड्रकोऽपि तदुद्योगम् उपलभ्य मगारतः अक्षौहिणीभ्यां संयुक्तो निश्चक्रामपुराद्रुतं तस्य काशीपतिर्मित्रं पार्ष्णिग्राहोऽन्वयान् नृप अक्षौहिणीभिस्तिसृभिः अपश्यत् पौण्ड्रकं हरिः शङ्कार्यसि गदाशार्ङ्ग श्रीवत्साद्युपलक्षितं बिभ्राणं कौस्तुभमणिं वनमाला विभूषितं कौशेयवाससी पीते वसानं गरुडध्वजम् अमूल्यमौल्याभरणं स्फुरन्मकरकुण्डलं दृष्ट्वा तमात्मनस्तुल्यवेषं कृत्रिममास्तितं यथा नटं रङ्गगतं विजहासभृशं हरिः शूलैर्गदाभिः परिगैः शक्तिष्टिप्रासतोमरैः असिभिः पट्टिशैर्बाणैः प्राहरन्नरयो हरिम् कृष्णस्तु तत्पौण्ड्रककाशिराजयोः बलं गजस्यन्धनवाजिपत्तिमत् गदासि चक्रेषुभिरार्धयद्भृशं यथा युगान्ते हुतभुक् पृथक् प्रजाः आयोधनं तत्र धवाजिकुञ्जर द्विपत्करोष्ट्रैर् अरिणावकण्डितैः बभौचितं मोदवहं मनस्विनाम् आक्रीडनं भूतपतेरिवोल्बनम् अताग पौण्ड्रकं शौरिः भो भोः पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तान्यस्त्राण्युत्सृजामि ते ध्याजयिष्येऽभिधानं मे यत्त्वयाज्ञमृषा धृतं व्रजामि शरणं तेऽद्य यदि नेच्छामि संयुगम् इति क्षिप्त्वा शितैर्बाणैः विरतीकृत्य पौण्ड्रकं शिरोवृच्छद्रताङ्गेन वज्रेणेन्द्रो यथा गिरेः तथा काशीपतेः कायात् शिरवुत्कृत्य पत्रिभिः न्यपादयत् काशीपुर्यां पद्मकोशमिवानिलः एवं मत्सरिणं हत्वा पौण्ड्रकं ससकं हरिः द्वारकामाविशत्सिद्धैः गीयमानकथामृतः स नित्यं भगवद्ध्यान प्रध्वस्ता किल बन्धनः बिभ्राणश्च हरिराजन् स्वरूपं तन्मयोऽभवत् शिरः पतितमालोक्य राजद्वारे सकुण्डलं किमिदं कस्य वा वक्त्रम् इति संशिष्यरे जनाः राज्ञः काशीपते ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराश्च हता राजन् नातनातेति प्रारुदन् सुदक्षिणस्तस्य सुतः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्याम्यपचितिं पितुः इत्यात्मनाभिसन्धाय सोपाध्यायो महेश्वरं सुदक्षिणोर्चयामास परमेन समाधिना प्रीतो विमुक्ते भगवान् तस्मै वरमदाद्भवः पितृहन्ध्रुवदोपायं स वव्रे वरमीप्सितं दक्षिणाग्निं परिचर ब्राह्मणैः सममृद्विजम् अभिचारविधानेन स चाग्निः प्रमतैर्वृतः साधयिष्यति सङ्कल्पम् अब्रह्मण्ये प्रयोजितः इत्यादिष्टस्तथा चक्रे कृष्णायाभिचरन् व्रती ततोऽग्निरुत्थितः कुण्डान् मूर्तिमानतिभीषणः तप्तताम्रशिकाश्मश्रुः अङ्गारोद्गारिलोचनः दंष्ट्रोग्रभ्रुकुटीदण्ड कठोरास्य स्वजिह्वया आलिहन् सृक्किनी नग्नो विदुन्वन् स्त्रिशिकं ज्वलन्
पद्भ्यां तालप्रमाणाभ्यां कम्पयन् नवनीतलं सोऽभ्यदावद्वृतो भूतैः द्वारकां प्रदहन् दिशः तमाभिचारदहनम् आयान्तं द्वारकौकसः विलोक्य तत्र सुसर्वे वनदाये मृगायता अक्षैः सभायां क्रीडन्तं भगवन्तं भयातुराः त्राहि त्राहि त्रिलोकेश वह्नेः प्रदहतः पुरं श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च साध्वसं शरण्यः सम्प्रहस्याः मा वैष्टेभ्यवितास्म्यहं सर्वस्यान्तर्बहिः साक्षी कृत्यां माहेश्वरीं विभुः विज्ञाय तद्विघातार्थं पार्श्वस्थं चक्रमादिशत् तत्सूर्यकोटिप्रतिमं सुदर्शनं जाज्वल्यमानं प्रलयानलप्रभं स्वतेजसाकं ककुभोतरोदसी चक्रं मुकुन्दास्त्रमताग्निमार्दयत् कृत्यानलः प्रतिहतः सरताङ्गपानेः रस्त्रौजसा नृपभग्नमुखो निवृत्तः वाराणसीं परिसमेत्य सुदक्षिणं तं सर्द्विग्जनं समदहत् स्वकृतो विचारः चक्रं च विष्णोस्तदनुप्रविष्टं वाराणसीं साटसभालयापनां सगोपुराटालककोष्ठसङ्कुलां सकोशहस्त्यश्वरतान्नशालां दग्ध्वा वारणासीं सर्वां विष्णोश्चक्रं सुदर्शनं भूय पार्श्वमुपातिष्ठत् कृष्णस्याक्लिष्टकर्मणः य एतत् श्रावयेन्मर्त्य उत्तमश्लोकविक्रमं समाहितो वा शृणुयात् सर्वपापैः प्रमुच्यते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पौण्ड्रकाधिवदो नाम षट्षष्टितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ सप्तषष्टितमोऽध्यायः। राजोवाच भूयोऽहं श्रोतुम् इच्छामि रामस्याद्भुतकर्मणः अनन्तस्याप्रमेयस्य यदन्यत्कृतवान् प्रभुः। श्रीशुक उवाच नरकस्य सखा कश्चिद् द्विविधो नाम वानरः सुग्रीवसचिवसोत भ्राता मैन्दस्य वीर्यवान् सख्यो सोपचितिं कुर्वन् वानरो राष्ट्रविप्लवं पुरग्रामाकरान् घोषान् अदहद्वह्निमुत्सृजन् क्वचित् स शैलान् उत्पाट्य तैतेषान् समचूर्णयत् आनर्तान् सुतराम् एव यत्रास्ति मित्रः हरिः क्वचित् समुद्रमध्यस्थो दोर्भ्याम् उत्क्षिप्य तज्जलं देशान्नागायुतप्राणो वेलाकुलानमज्जयत् आश्रमान् ऋषिमुख्यानां कृत्वा भग्नवनस्पतीन् अदूषयच्चक्रुन्मूत्रैः अग्नीन् वैतानिकान् कलह पुरुषान् योषितो दृप्तः क्ष्मावृद्ध्रो निगुहासु सः निक्षिप्य चाप्यदाच्चैलैः
पेशस्कारीव कीटकम् एवं देशान् विप्रकुर्वन् दूषयंश्च कुलस्त्रियः श्रुत्वा सुललितं गीतं गिरिं रैवतकं ययौ तत्रापश्यद्यदुपतिं रामं पुष्करमालिनं सुदर्शनीय सर्वाङ्गं ललनायूतमध्यगं गायन्तं वारुणीं पीत्वा मदविह्वललोचनं विभ्राज्यमानं वपुषा प्रभिन्नम् इव वारणं दुष्टशाखां मृगशाखाम् आरूढः कम्पयन् द्रुमान् चक्रे किल किला शब्दम् आत्मानं सम्प्रदर्शयन् तस्य धार्ष्ट्यं कपेर्वीक्ष्य तरुण्यो जातिचापलाः हास्यप्रिया विजहसुः बलदेव परिग्रहाः ता हेलयामास कपिः भ्रूक्षेपैः सम्मुखादिभिः दर्शयन् स्वगुदं तासां रामस्य च निरीक्षतः तं ग्राव्ना प्राहरत् क्रुद्धो बलः प्रहरतां वरः स वञ्चयित्वा ग्रावाणं मदिराकलशं कपिः गृहीत्वा हेलयामास दूर्तस्तं कोपयन् हसन् निर्बिध्य कलशं दुष्टो वासांस्यास्पालयद्भलं कदर्थीकृत्य पलवान् विप्रचक्रे मदोद्धतः तं तस्या विनयं दृष्ट्वा देचांश्च तदुपद्रुतान् क्रुद्धो मुसलमाधत्त हलं चारिजिगांसया द्विविधोऽपि महावीर्यः शालमुद्यम्य पाणिना अभ्येत्य तरसा तेन बलं मूर्धन्यताटयन्त् तं तु सङ्कर्षणो मूर्ध्नि पतन्तमचलो यथा प्रतिजग्राग बलवान् सुनन्देनाहनच्छतं मुसलाहतमस्तिष्को विरेजित् रक्तधारया गिरिर्यथा गैरिकया प्रहारं नानुचिन्तयन् पुनरन्यं समुत्क्षिप्य कृत्वा निष्पत्रमोजसा तेनाहनत्सु संकृतः तं बलशतधाच्चिनते ततोऽन्येन रुषा जग्नि तं चापि शतधाच्चिनते एवं युध्यन् भगवता भग्ने पुनः पुनः आकृष्य सर्वतो वृक्षान् निर्वृक्षमकरोद्वनं ततो मुञ्चच्चिलावर्षं बलस्योपर्यमर्षितः तत्सर्वं चूर्णयामास लीलया मुसलायुधः स बाहूतालसङ्काशौ मुष्टीकृत्य कपीश्वरः आसाद्य रोहिणीपुत्रं ताभ्यां वक्षस्यरुरुजते यादवेन्द्रोऽपि तं दोर्भ्यां त्यक्त्वा मुसललाङ्गले जत्रावभ्यर्दयत् क्रुद्धः सोपतद्रुधिरं वमन्ने चकम्पेतेन पतता सटङ्कः स वनस्पतिः पर्वतः कुरुशार्धूल वायुना नौरिवाम्भसि जयशब्दो नमः शब्दः साधु साध्विति चाम्बरे सुरसिद्धमुनीन्द्राणाम् आसीत् कुसुमवर्षिणाम् एवं निहत्य द्विविधं जगद्व्यतिकरावहं संस्तूयमानो भगवान् जनै स्वपुरमाविशते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे द्विविधवधो नाम सप्तषष्टितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।